नमो नमः। एतस्मिन्नेव अन्वयरचनाक्रमे वयं तृतीयपाठे तं विषयम् अनुसरामः। वयं पूर्वपाठपर्यन्तं दृष्टवन्तः यत् सः राजा दिलीपः धेनोः सेवां विदधाति। सा यत्र यत्र गच्छति तत्र तत्र महाराजः अपि गच्छति, तस्याः सेवां करोति इत्यादि वयं दृष्टवन्तः। इदानीम् अग्रिमं श्लोकं तस्यां शृङ्खलायां वयं पठामः। यः श्लोकः अत्र लिखितः अस्ति, भवत्सु सर्वेषु निवेदनमस्ति स्वस्य कोविदपुस्तकं स्वीकृत्य तत्रापि एतान् सर्वान् विषयान् पठन्तु इति। किमर्थम् इत्युक्ते तदा पठनस्यापि अस्माकम् अभ्यासः भवति। भाषापठनस्य प्रमुखेषु अंशेषु पठनम् इत्यपि महत्त्वपूर्णः अंशः अस्ति। भवन्तः सर्वे स्वस्य कोविदपुस्तकं पश्यन्तः सन्ति इति मत्वा तस्य आधारेण अहम् अग्रे गच्छामि। श्लोकं पठामः। मरुत्प्रयुक्ताश्च मरुत्सखाभम् तमर्च्यमारादभिवर्तमानम् अवाकिरन् बाललताः प्रसूनैः आचारलाजैरिव पौरकन्याः इति। क्रमेण एतस्य पदविभागं कुर्मः। मरुत्प्रयुक्ताः च मरुत्सखाभं तम् अर्च्यम् आरात् अभिवर्तमानम् अवाकिरन् बाललताः प्रसूनैः आचारलाजैः इव पौरकन्याः इति। अत्र सन्धियुक्तपदानि यानि सन्ति तानि एकदा पश्यामः। प्रयुक्ताश्च इति अस्ति, तत्र प्रयुक्ताः च इति सन्धिविच्छेदः भवति। दीर्घः यः शब्दः अत्र दृश्यते तत्र चतुर्णां सन्धीनाम् एकत्रीकरणम् अस्ति। तम् अर्च्यम् आरात् अभिवर्तमानम् इति। तमर्च्यमारात् अभिवर्तमानम् इति तस्य एकैव शब्दः तत्र दृश्यते। अनन्तरम् आचारलाजैः इव आचारलाजैरिव इति। एवं सन्धिपृथक्करणेन तत्र कानि कानि पदानि इति वयं पृथक् कर्तुं शक्नुमः। अग्रे एतस्य अन्वयः कथम् इति चेत् मरुत्प्रयुक्ताः बाललताः आरात् अभिवर्तमानं मरुत्सखाभम् अर्च्यं तं पौरकन्याः आचारलाजैः इव प्रसूनैः अवाकिरन् इति। यानि पदानि अस्माभिः ततः पृथक् कृतानि सन्धिसमासादि विषयान् स्वीकृत्य तेषां सर्वेषां पदानाम् एकः वाक्यविशेषः, अर्थसहित रचनायुक्तवाक्यविशेषः अस्माभिः निर्मितः। प्रतिपदार्थं वयं तत्र पठामः एव। अग्रे तात्पर्यं पश्यामः। तात्पर्ये का स्थितिः अस्ति इत्युक्ते यदा दिलीपः अरण्ये गच्छति स्म, कुत्र धेनोः पृष्ठतः, तदा कीदृशं चित्रमासीत् तस्य चित्रस्य वर्णनम् अत्र एतस्मिन् श्लोके कृतमस्ति। तदा मार्गपार्श्वे, मार्गम् उभयतः लताः सन्ति उपरि। ताः लताः पुष्पाणि ततः अवकीर्णवत्यः इति। तत्र किं कारणं, किमर्थं पुष्पाणि अधः पतितानि? वायुः तत्र कारणं। वायुः यदा वाति तदा तानि पुष्पाणि महाराजस्य उपरि पतन्ति इति। यदा दिलीपः नगरात् बहिः गच्छति स्म, तस्य यदा सः स्वराज्ये आसीत् तदानीन्तनं स्मरणमपि कविः अत्र करोति। किम् इत्युक्ते यदा सः स्वराज्ये आसीत्, राज्यतः बहिर्गच्छति स्म, तदा तस्य पुरस्य नगरस्य याः बालिकाः आसन् ताः बालिकाः एवमेव साम्प्रदायिकपद्धत्या लाजाः याः भवन्ति, धान्यस्य उष्णीकरणानन्तरं
याः निर्मीयन्ते लाजाः ताः लाजाः तस्य महाराजस्य उपरि अवकिरन्ति स्म इति। अत्र सः सम्प्रदायः एव स्मृतः। कः सम्प्रदायः? यदा महाराजः राज्यात् बहिः गच्छति तदा पौरबालाः पौरकन्याः तस्य पुरस्य नगरस्य कन्याः लाजाः अवकिरन्ति यथा राज्ये, तथा एव वने विचरणं कुर्वतः एतस्य उपरि लताः प्रसूनानि पुष्पाणि अवकिरन्ति इति तस्य अर्थः। अत्र कवि किं वक्तुम् इच्छति इत्युक्ते सः महाराजः केनचित् उत्तमेन विचारेण तत्र गतवान् अस्ति धेनुसेवां कर्तुं, तत्रापि तस्य राजोपचारः एताभिः लताभिः कृतः इति तत्र तादृशं साधर्म्यं कविः दर्शयति। एवम् इदानीम् अग्रे अन्वयरचनां पश्यामः। प्रथमं किं? क्रियापदम् अवाकिरन् इति। निक्षिप्तवत्यः इति अर्थः तत्र दत्तः अस्ति। तर्हि प्रश्नानां शृङ्खलाम् आरभामहे वा? प्रथमः प्रश्नः, काः अवाकिरन् इति चेत् बाललताः अवाकिरन्, तद् कर्तृपदम्। कीदृश्यः बाललताः? तासां बाललतानां विशेषणं द्रष्टव्यमिति कारणेन कीदृश्यः बाललताः? मरुत्प्रयुक्ताः, वायुना प्रयुक्ताः इति। कैः अवाकिरन्? प्रसूनैः अवाकिरन् इति। कम् अवाकिरन्? तम् अवाकिरन् इति। श्लोकस्य आधारेण तम् अवाकिरन्। कीदृशं तम् इति चेत् अभिवर्तमानं तम्। कुत्र अभिवर्तमानम्? आरात्, समीपतः इति। पुनः कीदृशं? मरुत्सखाभं तम् इति। पुनः कीदृशम्? अर्च्यं तम् इति। कथमिव अवाकिरन्? कीदृशम् अवाकरणम् आसीत् तद्? तत् पूर्वतनं स्मारणं कारयित्वा वदति, पौरकन्याः आचारलाजैः इव अत्रापि अवाकिरन् इति। एवं क्रमेण अस्माकम् अन्वयरचनायाः निमित्तं प्रश्नः अत्र अस्माभिः पृष्टः। अत्रापि सः एव विषयः अस्माभिः स्मर्तुं शक्यते। कः विषयः? पुनः कीदृशं, पुनः कीदृशं, पुनः कीदृशम् इति विशेषणानाम् एकैकस्यापि विशेषणपदस्य तत्र ग्रहणं यथा भवेत् तथा तावद्वारं सः प्रश्नः पृष्टः अस्ति। तद्वयम् अवगच्छामः। अग्रे पदानाम्, अत्र यानि पदानि अस्माभिः पृथक् कृतानि तेषां पदानां विवरणं पश्यामः। मरुत्प्रयुक्ताः इति शब्दः आकारान्तः स्त्रीलिङ्गशब्दः, प्रथमाविभक्तेः बहुवचनं। च अव्ययं वयं ज्ञातवन्तः। मरुत्सखाभ इति शब्दः अकारान्तः पुल्लिङ्गशब्दः, द्वितीयाविभक्तेः एकवचनं तत्। पुनः दकारान्तः शब्दः तम् इति आसीत् खलु, तद् इति शब्दः मूलतः दकारान्तः पुल्लिङ्गः, द्वितीयाविभक्तेः एकवचनं तद्। अर्च्य इति शब्दः अकारान्तः पुल्लिङ्गः, तस्यापि द्वितीयाविभक्तेः एकवचनं। आरात् इति किम्? अव्ययं, यतोहि तस्य व्ययः कुत्रापि न भवति। अनन्तरम् अभिवर्तमान इति शब्दः अकारान्तः पुल्लिङ्गः, तस्यापि द्वितीयाविभक्तेः एकवचनमत्र प्रयुक्तमस्ति। अनन्तरं क्रियापदं, तत् किमिति वदति? अवाकिरन्, तत्र अव इति उपसर्गः, कृ इति धातुः, परस्मैपदी धातुः सः, तस्य भूतकालः लङ्लकारः प्रथमपुरुषस्य एकवचनम् इति तस्य व्याकरणम् अस्ति। बाललता इति शब्दः वयं दृष्ट्वा एव इदानीम् अवगन्तुं शक्नुमः इति भाति। आकारान्तः स्त्रीलिङ्गः बाललता शब्दः, तस्य प्रथमाविभक्तेः बहुवचनं। प्रसून इति शब्दः पुष्पम् इति अर्थः, नपुंसकलिङ्गः अकारान्तशब्दः, तृतीयाविभक्तेः बहुवचनं प्रसूनैः इति। अनन्तरम् आचारलाज इति शब्दः अकारान्तः पुल्लिङ्गशब्दः लाजाः इति। तृतीयाविभक्तेः नित्यं बहुवचनम् इति अत्र शब्दः उपयुक्तः अस्ति।
नित्यं बहुवचनम् इत्यस्य कः अर्थः? सः शब्दः अकारान्तः पुल्लिङ्गः, किन्तु एकवचनं बहुवचनं तत्र न प्रयुज्यते, सर्वदापि बहुवचने एव प्रयोगः भवति इति अस्माभिः स्मर्तव्यम्। अतः लाजाः, लाजान् इत्यादि इत्यादि सर्वबहुवचनरूपाणि एव तत्र प्रयुक्तानि भवन्ति। इव इति किं? पुनः अव्ययम्। पौरकन्या आकारान्तः स्त्रीलिङ्गः शब्दः, तत्र प्रथमाविभक्तेः बहुवचनम्। एवं तेषां पदानां सामान्यरीत्या विवरणं कीदृशम् इति वयं ज्ञातवन्तः। लघु अंशः इति भासते, प्रथमपुस्तकतः नाम प्रवेशतः यद्वयं पठन्तः स्मः तस्य पुनरावृत्तिरेव अस्ति खलु इत्यपि। अतः एषः पदविवरणम् इति विभागः अस्माभिः बहु श्रद्धया पठनीया स्यात्। अस्तु, समासान्तरे पश्यामः एतस्य श्लोकस्य। मरुता प्रयुक्ताः मरुत्प्रयुक्तः इति तृतीया तत्पुरुषसमासः एषः। मरुतः सखा, मरुत् इति दकारान्तशब्दः, तस्य षष्ठी। मरुतः सखा मरुत्सखः, अतः षष्ठी तत्पुरुषः इति। मरुत्सखस्य आभा, मरुत्सखाभा, तादृशी एव आभा यस्य, मरुत्सखस्य आभा इव आभा यस्य सः मरुत्सखाभः इति बहुव्रीहि समासः। बालाश्च ताः लताश्च बाललताः इति कर्मधारय समासः। आचारार्थाः लाजाः आचारलाजाः, तैः आचारलाजैः इति पुनः तत्पुरुषसमासः। पौराः च ताः कन्याः च पौरकन्याः कर्मधारय समासः। एवं केवलं श्लोकानाम् अर्थावगमनदृष्ट्या समासः इति न, कोविदपुस्तके भाषापाठस्य प्रथमसोपाने वयं यान् समासान् तत्र पठन्तः स्मः तेषामपि पुनस्मारणम् एतेषां श्लोकानां समासपठनेन अस्माकं भवतु इति अपेक्षा। अग्रे अपरं श्लोकं पश्यामः। ततः अग्रे एतस्य पाठस्य द्वितीयश्लोकं पश्यामः। एतस्मिन् श्लोके सः महाराजः अग्रे कथं सेवां करोति स्म, कः तस्य हेतुः आसीत् इति अर्थदृष्ट्या दत्तमस्ति। वयं तु अन्वयक्रमदृष्ट्या एतं श्लोकं पठामः। इत्थं व्रतं धारयतः प्रजार्थं समं महिष्या महनीयकीर्तेः सप्तव्यतीयुस्त्रिगुणानि तस्य दिनानि दीनोद्धरणोचितस्य इति श्लोकः। तस्य इदानीं पदविभागं पश्यामः। इत्थं व्रतं धारयतः प्रजार्थं समं महिष्या महनीयकीर्तेः सप्त व्यतीयुः त्रिगुणानि तस्य दिनानि दीनोद्धरणोचितस्य इति एतस्य पदविभागः। अन्वयवाक्यदृष्ट्या कथं भवति? इत्थं प्रजार्थं महिष्या समं व्रतं धारयतः महनीयकीर्तेः दीनोद्धरणोचितस्य तस्य त्रिगुणानि सप्त दिनानि व्यतीयुः। अत्र विशेषद्वयम्, एकं तु सन्धिदृष्ट्यापि व्यतीयुः त्रिगुणानि, अग्रे सप्त इति अस्ति। त्रिगुणानि सप्त इत्यत्र त्रीणि तस्य सप्त इति संख्यया सह गुणनं करणीयं, ततः 21 इति संख्या प्राप्यते। कः अर्थः? तस्य त्रिगुणानि सप्त दिनानि इत्युक्ते 21 दिनानि व्यतीयुः समाप्तानि इति तस्य अर्थः। श्लोकरचनासन्दर्भे एतादृशानामपि शब्दानां प्रयोगः क्रियते स्म इति श्लोकरचनायाः वैशिष्ट्यम्
अस्माभिः अवगन्तव्यम्। अग्रे अर्थदृष्ट्या इतोपि अग्रे स्पष्टीकरणं यदा भवेत् तदा आनन्दः भविष्यति। तात्पर्यं किं तत्र कथानकम् आधृत्य पश्यामः। एवं चक्रवर्ती दिलीपः पत्न्या सुदक्षिणया सह व्रतं गृहीतवान्। अत्र महिषी इति शब्दः अस्ति, महाराज्ञी इति तस्य अर्थः। सन्तानप्राप्तिः एव तस्य उद्देशः आसीत्, वयं कथानकस्य आरम्भे दृष्टवन्तः। सः कः? राजा दिलीपः दीनानाम् उद्धारे सदा दत्तचित्तः भवति स्म, सदा तस्य मनसि तदेव भवति स्म इति। तस्य कीर्तिः सर्वत्र प्रसृता आसीत्। प्रतिदिनं सः नन्दिन्याः सेवां करोति स्म। एवं 21 दिनानि अतीतानि। 21 इति शब्दः कुतः आगतः? सा संख्या कुतः प्राप्तः? 7 त्रिगुणानि दिनानि व्यतीयुः इति 7 त्रिगुणितं कृत्वा 21 इति संख्या अस्माभिः प्राप्ता। तर्हि अन्वयरचनां पश्यामः। व्यतीयुः इति क्रियापदम्। कानि व्यतीयुः इति चेत् दिनानि व्यतीयुः, कर्तृपदं तत्। कति दिनानि? 7। कीदृशानि 7? त्रिगुणानि। कस्य दिनानि? तस्य दिनानि, महाराजस्य इति। कीदृशस्य? तस्य। विशेषणमिति कारणेन कीदृशशब्दस्य प्रयोगः। दीनोद्धरणोचितस्य। पुनः कीदृशस्य? महनीयकीर्तेः। पुनः कीदृशस्य? धारयतः। किं धारयतः? व्रतं धारयतः। कया समं धारयतः? महिष्या समं व्रतं धारयतः। किमर्थं धारयतः? प्रजार्थं धारयतः। कथं धारयतः? इत्थं धारयतः। एवं प्रकारेण धारयतः इति अर्थः। एवं क्रमेण तस्य अन्वयरचनामपि वयं दृष्टवन्तः। अग्रे पदानां विवरणं पश्यामः। प्रथमम् इत्थम् इति अव्ययम्। अनन्तरं व्रतशब्दः अकारान्तः नपुंसकलिङ्गशब्दः द्वितीया विभक्तेः एकवचनं। धारयत् इति शब्दः तकारान्तः पुंलिङ्गः, तस्य षष्ठी विभक्तेः एकवचनं धारयतः इति। प्रजार्थ इति शब्दः अकारान्तः नपुंसकलिङ्गः द्वितीया विभक्तेः एकवचनं। समम् अव्ययम्। महिषी इति शब्दः ईकारान्तः स्त्रीलिङ्गशब्दः तृतीया विभक्तेः एकवचनं तद्। महनीयकीर्ति इति शब्दः इकारान्तः शब्दः। महिषी इति ईकारान्तशब्दः, महनीयकीर्ति इति इकारान्तशब्दः। दीर्घस्य ह्रस्वस्य अत्र अस्माभिः अवधानं करणीयम्। पुल्लिङ्गशब्दः एषः षष्ठी विभक्तेः एकवचनं महनीयकीर्तेः इति। अनन्तरं सप्तन् इति शब्दः। वयं 7 इति संख्यां जानीमः, किन्तु मूलं कीदृशं तस्य? नकारान्तः शब्दः सः सप्तन् इति। त्रिलिङ्गकः इति एषः पुनः एकः विशेषः अस्माभिः पठितुं लभ्यते। त्रिलिङ्गकः शब्दः कः अर्थः पश्यामः। नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः नित्यं बहुवचनम् इति उक्तं। विषयद्वयं। प्रथमः विषयः त्रिलिङ्गकः, अनन्तरं नित्यबहुवचनान्तः। कः अर्थः? सरलं बहु स्पष्टं वयम् इतः अवगन्तुं शक्नुमः। 7 इति या संख्या अस्ति सा एकवचनं तु भवितुं नार्हति, द्विवचनमपि भवितुं नार्हति, अतः नित्यबहुवचनान्तः। पुरुषाः इति चिन्तयतु। 7 पुरुषाः, 7 महिलाः, 7 फलानि। अतः कथमपि तस्य त्रिषु लिङ्गेषु उपयोगं कर्तुं शक्नुमः इति कारणेन त्रिलिङ्गकः शब्दः इति अस्माभिः अत्र अवगन्तव्यम्। अग्रे क्रियापदशब्दः वि अति इति उपसर्गद्वयं तत्र अस्ति। उपसर्गद्वयपूर्वकः इण् धातुः, गत्यर्थकः धातुः, तस्य परस्मैपदिनः धातोः भूतकालः लिट् लकारः
इति अस्ति तस्य प्रथमपुरुषस्य बहुवचनं। प्रथमपाठे, द्वितीयपाठे, तृतीयपाठे त्रिषु अपि स्थानेषु भूतकालः आसीत्। एकत्र लुङ् लकारः आसीत्, पूर्वं लङ् लकारः आसीत्, इदानीं लिट् लकारः अस्ति। भूतकालः त्रयः अपि, किन्तु त्रयाणामपि लकारः भिन्नः, अर्थः अपि भिन्नः इति वयं पूर्व अभ्यासक्रमेषु पठितवन्तः स्मः। अत्र स्मर्तव्यम्। अग्रे त्रिगुणशब्दः, अकारान्तः, नपुंसकलिङ्गशब्दः, प्रथमाविभक्तेः बहुवचनम्। अग्रे दकारान्तः एव शब्दः, पुल्लिङ्गे षष्ठीविभक्तेः एकवचनं, तस्य इति रूपम्। अनन्तरम् अकारान्तः दिनशब्दः, नपुंसकलिङ्गशब्दः, प्रथमाविभक्तेः बहुवचनम्। अनन्तरं दीनोद्धरणोचित इति शब्दः, अकारान्तः शब्दः, पुल्लिङ्गे षष्ठीविभक्तेः एकवचनम्। एवं क्रमेण अत्र श्लोके आगतानां सर्वेषां पदानां परिचयम् अपि वयं प्राप्तवन्तः। यत्र यत्र वैशिष्ट्यमस्ति तत्र तत्र वयम् अधोलिखितं कृत्वा स्थापयामः, तस्य वारं वारं पठनं कुर्मः। अन्ये विषयाः वारं वारम् आगताः इति कारणेन अस्माकं स्मरणे भवन्ति, किन्तु विशेषाः ये सन्ति तेषां विषये अस्माभिः अधिकम् अवधानं करणीयम्। अत्र समासाः के सन्ति? महनीया कीर्तिः यस्य सः, महनीयकीर्तिः इति बहुव्रीहिः समासः। दीनानाम् उद्धरणं, दीनोद्धरणम् इति षष्ठी तत्पुरुषसमासः। दीनोद्धरणे उचितः, योग्यः, दीनोद्धरणोचितः इति तस्य इत्युक्ते सप्तमी तत्पुरुषसमासः इति। एवं क्रमेण वयम् एतस्य श्लोकस्य समस्तपदानामपि विवरणं प्राप्तवन्तः। एवम् आहत्य क्रमेण तृतीयपाठस्यापि श्लोकद्वयं वयं पठितवन्तः। वयम् एतस्य पूर्वं यथा यथा पठन्तः स्मः तस्य सर्वस्यापि पुनस्मारणं कुर्वन्तः एव अग्रे गच्छामः चेत् विषयः अस्माकं तिष्ठति। धन्यवादः।